ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् अष्टादश सर्गः। वालिवधसमर्थनम् इत्युक्त प्रश्रितं वाक्यं धर्मार्थसहितं हितं परुषं वालिना रामः निहतेन विचेतसा तं निष्प्रभमिवादित्यं मुक्ततोऽयं इवाम्बुदम् उक्तवाक्यं हरिश्रेष्ठम् उपशान्तमिवानलं धर्मार्थगुणसम्पन्नं हरीश्वरमनुत्तमम् अधिक्षिप्तस्तदा रामः पश्चात् वालिनमब्रवीत्। धर्ममर्थं च कामं च समयं चापि लौकिकम् अविज्ञाय कथं बाल्याद् मामिहाद्य विगर्हसे अस्पृष्ट्वा बुद्धिसम्पन्नान् वृद्धानाचार्यसम्मतान् सौम्यवानरचापल्याद् त्वं मां वक्तुमिहेच्छसि। इक्ष्वाकूणामियं भूमिः सशैलवनकानना मृगपक्षिमनुष्याणां निग्रहप्रग्रहावपि तां पालयति धर्मात्मा भरतः सत्यवान् ऋजुः। धर्मकामार्थतत्त्वज्ञः निग्रहानुग्रहे रतः नयश्च विनयशोभं यस्मिन् सत्यं च सुस्थितं विक्रमश्च यथा दृष्टः स राजा देशकालविन् तस्य धर्मकृतादेशाः वयमन्ये च पार्थिवाः शरामो वसुतां कृष्णां धर्मसन्तानमिच्छवः तस्मिन् नृपदिशार्दूले भरते धर्मवत्सले पालयत्यखिलां भूमिं कच्छरे धर्मनिग्रहं ते वयं धर्मविप्रष्टं स्वधर्मे परमे स्थिताः भरदाज्ञां पुरस्कृत्य निगृह्णीमो यथाविधिं त्वं तु संक्लिष्टधर्मा च कर्मणा च विगर्हितः कामतन्त्रप्रधानश्च न स्थितो राजवर्त्मनि। ज्येष्ठो भ्राता पिता चैव यच्च विद्यां प्रयच्छति त्रयस्ते पितरो ज्ञेयाः धर्मे वर्त्मनि वर्तिनः। यवीयानात्मनः पुत्रः शिष्यश्चापि गुणोदितः पुत्रवत्ते त्रयश्चिन्त्याः धर्मच्छेदत्र कारणं सूक्ष्मपरमदुर्ज्ञेयः सतां धर्मप्लवङ्कम हृदिस्थ सर्वभूतानाम् आत्मा वेदशुभाशुभं चपलच्चपलैः सार्धं वानरैरकृतात्मभिः जात्यन्त इव जात्यन्तैः मन्त्रयन् रक्ष्यसे नु किम्। अहं तु व्यक्ततामस्य वचनस्य ब्रवीमि ते न हि मां केवलं रोषाद् त्वं विगर्हितुमर्हसि। तदेतत् कारणं पश्य यदर्थं त्वं मया हतः भ्रातुर्वर्तसि भार्यायां त्यक्त्वा धर्मं सनातनम् अस्य त्वं धरमाणस्य सुग्रीवस्य महात्मनः रुमायां वर्तसे कामात् स्नुषायां पापकर्मकृत् तद्व्यतीतस्य ते धर्मात् कामवृत्तस्य वानर भ्रातृभार्यावमर्शेऽस्मिन् दण्डोऽयं प्रतिपादितः न हि धर्मविरुद्धस्य लोकवृद्धादपेयुषः दण्डादन्यत्र पश्यामि निग्रहं हरियूतप न हि ते मर्शये पापं क्षत्रियोऽहं कुलोद्भवः औरसीं भगिनीं वापि भार्यां वाभ्यनुजस्य यः प्रचरेत नरकामात् तस्य दण्डो वद स्मृतः भरतस्तु महीपालः वयं चादेशवर्तिनः त्वं तु धर्मादतिक्रान्तः कथं शक्यमुपेक्षितुं गुरुर्धर्मव्यतिक्रान्तं प्राज्ञो धर्मेण पालयन् भरतः कामवृत्तानां निग्रहे पर्यवस्थितः वयं तु भरतादेशं विधिं कृत्वा हरीश्वर त्वद्विधान् भिन्नमर्यादान् नियन्तुं पर्यवस्थिताः सुग्रीवेण च मे सख्यं लक्ष्मणेन यथा तथा
दारराज्यनिमित्तं च निःश्रेयसि रतः समे प्रतिज्ञा च मया दत्ता तदा पावकसन्निधौ प्रतिज्ञाय कथं शक्यं मद्विदेनानवेक्षितुं तदेपि कारणैः सर्वैः महद्भिर्धर्मसंहितैः शासनं तव यद्युक्तं तद्भवान् अनुमन्यतां सर्वथा धर्म इत्येव द्रष्टव्यस्तव निग्रहः वयस्योपकर्तव्यं धर्ममेवानुपश्यतः शक्यं त्वयापि तत्कार्यं धर्ममेवानुवर्ततां श्रूयते मनुना गीतौ श्लोकौ चारित्रवत्सलौ गृहीतौ धर्मकुशलैः तत्तदाचरितं मया राजभिर्धृतदण्डास्तु कृत्वा पापानि मानवाः निर्मला स्वर्गमायान्ति सन्तसुकृतिनो यथा शासनाद्वा विमोक्षाद्वा तेन स्तेयाद्विमुच्यते राजात्वशासन् पापस्य तदवाप्नोति किल्बिषम् आर्येण मम मान्दाद्र व्यसनं घोरमीप्सितं श्रमणेन कृते पापे यथा पापं त्वया कृतम् अन्यैरपि कृतं पापं प्रमत्तैर्वसुधादिवैः प्रायश्चित्तं च कुर्वन्ति तेन तच्छाम्यते रजः तदलं परितापेन धर्मतः परिकल्पितः वदो वानरशार्दूल न वयं स्ववशे स्थिताः शृणुच्चाप्यपरं भूयः कारणं हरिपुङ्गव यश्रुत्वा हेतुमद्वीर न मन्युं कर्तुमर्हसि न मे तत्र मनस्तापः न मन्युर्हरियोतप वागुराभिश्च पाशैश्च कूढैश्च विविधैर्नराः प्रतिच्छन्ना च दृश्या च गृह्णन्ति सुबहून् प्रधावितान् वा वित्रस्तान् विस्रप्तां चाभिनिष्ठितान् प्रमत्तान् वा नरामां सार्थिनो भृशं विद्यन्ति विमुखां चाभि न च दोषोऽत्र विद्यते यान्ति राजर्षयश्चात्र मृगयां धर्मकोविदाः तस्मात् त्वं निहतो युद्धे मया बाणेन वानर अयुध्यन् प्रतियुध्यन् वा यस्माच्चागामृगो ह्यसि दुर्लभस्य च धर्मस्य जीवितस्य शुभस्य च राजानो वानरश्रेष्ठ प्रदातारो न संशयः तान्न हिंस्या न चक्रोशेन् नाक्षिपेन् नाप्रियं वदेन् देवा मनुष्यरूपेण चरन्त्येते महीतले त्वं तु धर्ममविज्ञाय केवलं रोषमास्थितः प्रदूषयसि मां धर्मे पितृपैतामहे स्थितम् एवमुक्तस्तु रामेण बाली प्रव्यतितो भृशं न दोषं राघवे दत्यौ धर्मेदि गदनिश्चयः प्रत्युवाच ततो रामं प्राञ्जलिर्वानरेश्वरः यत्त्वमात्तनरश्रेष्ठ तदेवं नात्र संशयः प्रतिवक्तुं प्रकृष्टे हि नापकृष्टस्तु शक्नुयाम् यदयुक्तं मया पूर्वं प्रमादादुक्तमप्रियं तत्रापि खलु मे दोषं कर्तुं नार्हसि राघव त्वं हि दृष्टार्थतत्त्वज्ञः प्रजानां च हिते रतः कार्यकारणसिद्धौ ते प्रसन्ना बुद्धिरव्ययां मामप्यगदधर्माणं व्यतिक्रान्तपुरस्कृतं धर्मसंहितया वाचा धर्मज्ञः परिपालय न त्वात्मानमहं शोचे न तारां न च बान्धवान् यथा पुत्रं गुणश्रेष्ठम् अङ्गदं कनकाङ्गदं स ममादर्शनाद्दीनः बाल्यात् प्रभृति लालितः तटाक इव पीताम्बुः उपशोषं गमिष्यति बालच्चाकृतबुद्धिश्च एकपुत्रश्च मे प्रियः तारेयो राम भवता रक्षणीयो महाबलः सुग्रीवे चाङ्गदे चैव विदक्ष्वं मदिमुत्तमं त्वं हि शास्ता च गोप्ता च
कार्याकार्यविदौ स्थितः या ते नरपते वृत्तिः भरते लक्ष्मणे च या सुग्रीवे चाङ्गदे राजन् तां त्वमादातुमर्हसि मद्दोषकृतदोषां तां यथा तारां तपस्विनीं सुग्रीवो नावमन्येत तथावस्थातुमर्हसि त्वया ह्यनुगृहीतेन राज्यं शक्यमुपासितुं त्वद्वशे वर्तमानेन तव चित्तानुवर्तिना शक्यं दिवं चार्जयितुं वसुधां चाभिशासितुं त्वत्तोऽहं वदमाकाङ्क्षन् वार्यमानोऽपि तारयां सुग्रीवेन सह भ्रात्रा द्वन्द्वयुद्धमुपागतः इत्युक्त्वा सम्नतो रामं धिररामहरीश्वरः स तमाश्वासयद् रामः बालिनं व्यक्तदर्शनं सामसम्पन्नया वाचा धर्मतत्त्वार्थयुक्तया न सन्तापस्त्वया कार्यः एतदर्थं प्लवङ्कम न वयं भवता चिन्त्या नाभ्यात्मा हरिसत्तम वयं भवद्विशेषेण धर्मदः कृतनिश्चयाः दण्ड्येय पादये दण्डं दण्ड्यो यच्चाभिदण्ड्यते कार्यकारणसिद्धार्थौ उभौ तौ नावसीदतः तद्भवान् दण्डसंयोगात् अस्माद्विगतकिल्बिषः गतस्वां प्रकृतिं धर्म्यां धर्मदृष्टेन वर्त्मना त्यज शोकं च मोहं च भयं च हृदये स्थितं त्वया विधानं हर्यग्र्यं न शक्यम् अधिवर्तितुं यथा त्वय्यङ्गदो नित्यं वर्तते वानरेश्वर तथा वर्तेद सुग्रीवे मयि चापि न संशयः सतस्य वाक्यं मधुरं महात्मनः समाहितं धर्मपदानुवर्तिनः निशम्य रामस्य रणावमर्तिनः वचः सुयुक्तं निजगाद वानरः शराभितप्तेन विचेतसा मया प्रदूषितस्तं यदजानता प्रभो इदं महेन्द्रोपम भीमविक्रम प्रसादितस्तं क्षम मे नरेश्वर। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे वालीवधसमर्तनं नाम 18 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।